उपदेशपञ्चकम्। वेदो नित्यमधीयतां ततुदितं कर्म स्वनुष्ठीयतां तेनेशस्य विधीयताम् अपचितिः काम्ये मतिस्त्यज्यतां पापौकः परिदूयतां भवसुखे दोषो अनुसन्धीयताम् आत्मेच्छा व्यवसीयतां निजग्रहात् दूर्णं विनिर्गम्यताम् संगः सत्सु विधीयतां भगवतो भक्तिर्दृढा दीयतां शान्त्यादिः परिशीयतां दृढतरं कर्माशु सन्त्यज्यतां सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्त्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्धश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयतां दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्गोऽनुसन्तीयतां ब्रह्मास्मीति विभाव्यतामहरहर्गर्वः परित्यज्यतां देहेऽहं मतिरुज्झितां बुधजनैर्वातः परित्यज्यताम् क्षुद्व्याधिश्च चिकित्स्यतां प्रतिदिनं भिक्षौ शतं भुज्यताम् स्वात्मन्नं न तु याच्यतां विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यतां न तु वृथा वाक्यं समुच्चार्यताम् औदासीन्यमभीप्स्यतां जनकृपा नैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यतां परदरे चेतः समाधीयतां पूर्णात्मासु समीक्षतां जगति तं तत्पादितं दृश्यताम् प्राक्कर्म प्रविलाप्यतां चितिफलान्नाप्युत्तरैश्लिष्यताम् प्रारब्ध्वं द्विह भुज्यतामतः परब्रह्मात्मनास्तीयताम्। ओम श्री गुरुभ्यो नमः। गुर्वष्टकम् शरीरं स्वरूपं तदा वा कळत्रं यसचारुचित्रं धनं मेरुतुल्यं मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतत्ति जातम् मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं यशो मे कदं दिक्षु दानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्येन लग्नं गुरोरङ्घ्रिपद्मे ततः किं न भोगे न योगे न वाजिराजौ न कान्तामुखेनैव
वित्तेषु चित्तं मनशेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनशेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्थं पदं ब्रह्म संज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गुरुवष्टकं सम्पूर्णम्।